श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि सन्तः श्रीरङ्गपृथ्वीशचरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरेणवः सन्तः श्रीरङ्गपृथ्वीश चरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरेणवः भरताय परं नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजा यदुपज्ञमशेषतः प्रथितो राघवपादुकाप्रभावः वर्णस्तोमयीर्वकुलसुमनोवासनामुद्वहन्तीम् आम् आम्नायानां प्रकृतिमपरां संहितां दृष्टवन्तम् पादे नित्यप्रणिहितधियं पादुके रङ्गभर्तुः त्वन्नामानं मुनिमिह भजे त्वामहं स्तोतुकामः दिव्यस्थाना त्वमिव जगतीम् पादुके गाहमाना पादन्यासं प्रथममनघा यत्र चक्रे योगक्षेमं सकलजगतां त्वय्यधीनम् स वाचं दिव्या दिशतु वसुधा श्रोत्रजन्मा मुनिर्मे नीचेऽपि हन्त मम मूर्धनिर्विशेषम् तुङ्गेऽपि यन्निविशते निगमोक्तमाङ्गे प्राचेतसप्रभृतिभिः प्रथमोपगीतम् स्तोष्यामिरङ्गपतिपादुकयोर्युगम् तत् धत्ते मुकुन्दमणिपादुकयोर्निवेशात् वल्मीकसम्भवगिरा समतां ममोक्तिः गङ्गाप्रवाहपतितस्य किया निवस्यात् रथ्योदकस्य यमुना सलिलाद्विशेषः विज्ञापयामि किमपि प्रतिपन्नभीतिः प्रागेव रङ्गपति बिभ्रमपादुके त्वाम् व्यङ्क्तुम् क्षमाः सदसती विगताभ्यसूयाः सन्तः स्पृशन्तु सदयैर्हृदयै स्तुतिं ते अश्रद्दधनमपि नन्वधुना स्वकीये स्तोत्रे नियोजयसि माम् मणिपादुके त्वम् प्रमाणमिहरङ्गपतिस्तथात्वे तस्यैव देवि पदपङ्कजयोर्यथात्वम् यदा धारम् विश्वम् गतिरपि च यस्तस्य परमा तमप्येका धत्से दिशसि च गतिम् तस्य रुचिराम् कथम् साकंसारेर्द्रुहिणहर दुर्बोधमहिमा कवीनां क्षुद्राणां त्वमसि मणिपादुस्तुतिपदम् श्रुतप्रज्ञा सम्पन्महितमहिमानः कति कति स्तुवन्ति त्वां सन्तः श्रुतिकुहरकण्डूहरगिरः अहं त्वल्पस्तद्वद्यदिह बहुजल्पामि तदपि त्वदायत्तं रङ्गक्षितिरमणपादावनिविदुः यदेशस्तौमित्वाम् त्रियुगचरणत्रायिणिततः महिम्नः काहानिस्तव मम तु सम्पन्निरवधिः शुनालीढा कामम् भवतु सुरसिन्धुर्भगवती तदेशा किम्भूता स तु सपदि सन्तापरहितः मितः प्रेक्षालभक्षणपरिणमत्पञ्चशपदा मदुक्तिस्त्वय्येषा महितकविसम्भ्रम्भविषये न कस्येयं हास्य हरिचरणधातृक्षितितले मुहुर्वात्याधूते मुखपवनविस्फोर्जितमिव निःसन्देहनिजापकर्षविषयोत्कर्षोऽपि हर्षोदयप्रत्यूढक्रमभक्तिवैभवभवद्वैयात्यपाचालितः रङ्गधीशपतत्र वर्णनकृतारम्भैर्निगुम्भैर्गिराम् धर्मास्मदिजुवेङ्कटेश्वरकविर्नासी रमासीदति रङ्गक्ष्मापतिरत्नपादु भवतीम् तुष्टु सतो मे जत् दृम्भन्ताम् भवदीयषिञ्जितसुधासन्दोहसन्देहदाः श्लाघूर्णितचन्द्रशेखरजटा जङ्घालगङ्गापयः त्रासदेशविशृङ्खलप्रसरणोप्सिक् स्वयं सूक्तयः हिमवन्नलसेतुमध्यभाजा भरताभ्यर्चितपादुकावतं सः अतपो धनधर्मतः कवीनाम् अखिलेष्वस्मि मनोरथेष्व बाह्यः अनिदम् प्रथमस्य शब्दराशेरपदम् रङ्गधुरीण पादुके त्वाम् गतभीतिरभिष्टुवन् विमोहात् परिहासेन विनोदयामिनाथम् वृत्तिभिर्बहुविधभिराश्रिता वेङ्कटेश्वरकवेः सरस्वती अद्य रङ्गपतिरत्नपादुके नर्तकीव भवतीम् निषेवताम् अपारकरुणां बुधेस्तव खलु प्रसादादहम् विधातुमपि शक्नुयां शतसहस्रिकां संहितां तथापि हरिपादुके तव गुणौ घलेशस्थितेः उदाहृतिरियं भवेत् इति मितापि युक्ता स्तुतिः सूक्तिमापादयन्ती मनसि वचसि च त्वं सावधनाममस्याः निशमयति यथासौ निद्रया दूरमुक्तः सः लक्ष्म्या पादुके रङ्गनाथः पयिविहिता स्तुतिरेषा पदरक्षिणि भवति रङ्गनाथपदे तदुपरि कृता सपर्या नमतामिवना कि शिरसि त्वयि स्तुतिरेषा पदरक्षिणि भवति रङ्गनाथ पदे तदुपरि कृता सपर्या नमतामिवनाकीनां शिरसि इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे प्रस्तावपद्धतिः प्रथमा कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे वेदा नमः श्रीमते निगमान्तमहादेशिकाय नमः